श्री गणेशाय नमः हरि मह गणनांदवा गणपति गो हवामहे प्रियाण प्रियवति गो हवामहे निधिनांदवा निधिवति गो महे वसो मम

स्वस्ति स्तो धर्मकल्याणवृद्धिज साख्या धर्म कल्याणवृद्धि विनायकम् रयामित्यन्ताम् च स्वस्तिम् प्रबन्धुना स्वस्ति न ईन्दरो व्रद स वा स्वस्ति न बोखा स्वस्ति न रक्षो अरिष्ट मे मे स्वस्ति नो बृहस्पते हरिः ओम् सहस्र रेखा पुरुकः सहस्र सभो स भो सर्वदा सान्दुलम्ब सबिन्धु सिन्धु सुषकलान्तरङ्गभङ्गरञ्जितम् दिशस्तु पाप दिव्य संप्रदायक कलोमलोद भार हरि सर्वतीर्थनायक सुमत चक्र नकर चक्र चक्र वाक सर्वदे तदीय पाद पंकज नमा देवी नर्मदे कपिल गुलाल चुआ चंदन में सिंदूरेण सामुक्त सौभाग्यम प्रतिगृहता पिम सौभाग्य दुवियाणी इति नैवेद्यम् पूङ्गिफलम् महादेवा नाघाविलय ताम्बूलानि प्रतिवेदाम् नैवेद्यम् नैवेद्यामि नर्मदायै नमो नमः नैवेद्यम् नैविदयामि ओम् नमामि गङ्गे नौ पादपङ्गजम् सुरासुरेर्वामृत

सदा वसन्तम् प्रतिहार विन्दे भवम् भवामि सैदाम् नमामि मङ्गलम् भगवान् विष्णु मङ्गलम् गरुडाध्वज ध्वज मङ्गलरे कक्ष मङ्गलाय तनोहरे सर्व मङ्गल मङ्गले शिवे सर्वाद साधिके शरण्ये ट्रम्बके गौरे नारायणे नमोऽस्तु ते नारायण पुष्पाञ्जलिम् पुष्पापि निरु ॐ महो माल्यादि सुगन्धि माल्यात्यादिनि वे प्रभु मया निधानि पूजाधम् पुष्पाणिम् प्रतिगृह्य जगनेन जगन्मय धन्त देवास्तानि धर्माणि प्रथम्यासन्न ते अह नागम् महिमानः सतञ्जलपूर्वे साध्याः शान्ति देवाः इति मन्त्रपुष्पाञ्जलिं समर्पयामि नर्मदेवाद गीजे नमः मे पार्वतीपति हर हर महादेव नर्मदे हर नर्मदे हर नर्मदे हर

Thank you.